नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। मायाकल्पित मातृता मुखमृषाद्वैत प्रपंचाश्रयः सत्यज्ञानसुखात्मक श्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबंध विधूननेन परमानंदैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। प्रतिपन्नोपाधौ त्रैकालिक निषेध प्रतियोगित्वम् इत्यत्र प्रतियोगितावच्छेदकं किमिति पृष्टे स्वगतः असाधारणधर्मः इत्यभिप्रेत्य स्वरूपेणैव निषेधः अत्र समर्थ्यते इत्युक्तम्। न तु पारमार्थिकत्वाकारेण निषेधः। स्वरूपेणैव निषेधः समर्थनीयः इत्यत्र का युक्तिरुक्ता इत्युक्ते तथैव निषेधः प्रतीयते, श्रुतिवाक्यादपि तथैव निषेधः प्रतीयते, लोकेपि तथैव निषेधः प्रतीयते इति कृत्वा एवमेव निषेधो वक्तव्यः। तावता स्वरूपमेव प्रपञ्चस्य न भवति इत्यादिकं नास्ति। व्यावहारिकसत्ताकस्तु प्रपञ्चः तदानीमपि तिष्ठत्येव, तस्मात् भवदुक्तदोषाः न भवन्ति इत्युक्तम्। अन्यदपि वक्तव्यं, पारमार्थिकत्वाकारेण निषेध इति पक्षः इदानीं पूर्वोक्तकारणेन न स्वीकृतः इत्येव। सः अत्यन्तं स्वीकर्तुम् अशक्यः इति वा न स्वीकर्तव्यः इति वा नास्ति। भवदुक्तः यः दोषः तस्य पारमार्थिकत्वाकारेण निषेधः इति पक्षे भवता प्रदर्शितः यः दोषः स तु वारयितुं शक्यते। भवता दोषद्वयं प्रदर्शितम्, अन्योन्याश्रयः अनवस्था च इति। एतद्दोषद्वयं परिहर्तुं न शक्यते इति कृत्वा मया स्वरूपेण निषेधपक्षः स्वीकृतः इति तु न, किन्तु स्वरूपेण निषेधपक्ष एव वस्तुतः समर्थनीयः इति कृत्वा तथा स्वीकृतम् इति कश्चन विषयः ज्ञातव्यः। अस्तु, कथं तर्हि दोषस्य वारणं पारमार्थिकत्वाकारेण निषेधः इति पक्षे इति चेत् एवं ज्ञातव्यं, दोषद्वयं तत्र पृष्टम्। एकः अन्योन्याश्रयः। अन्योन्याश्रयः कथम् इत्युक्ते, पारमार्थिकत्वं नाम कालत्रय अबाध्यत्वम्, अबाध्यत्वं नाम बाध्यत्वाभावः, बाध्यत्वं च मिथ्यात्वं, मिथ्यात्वम् एतावता न सिद्धं। तस्मात् अयं प्रतियोगितावच्छेदकधर्मः मिथ्यात्वसिद्धेः पूर्वं निरूपयितुं न शक्यते इति भवता उक्तम्। अत्र अत्यन्तं सुलभं समाधानं। मिथ्यात्वं प्रपञ्चस्य मा सिद्ध्यतु, बाध्यत्वम् इति कश्चित् धर्मः क्वचित् न सिद्धो वा? बाध्यत्वम् इति कश्चित् धर्मः सिद्धः खलु? किं नाम बाध्यत्वम् इति निरूपयितुं शक्यते, तत् कुत्रचित् प्रदर्शयितुमपि शक्यते, अन्यथा दृष्टान्तोऽपि न सिद्ध्येत्। एवञ्च दृष्टान्तसिद्धिं कुर्वता मया तत्रैव बाध्यत्वं प्रथमतः समर्थ्यते।
तदेव बाध्यत्वमादाय अयमपि व्यवहारः क्रियते इत्येवं समर्थयितुं शक्यते, अथवा श्रुतिबलात् सिद्धम् इति समर्थयितुं शक्यते। अन्येपि उपायाः भवन्ति तत्र। अनन्तरम् अन्यः दोषः पृष्टः, पारमार्थिकत्वाकारेण निषेधः इत्युक्ते पारमार्थिकत्वाकारेण पारमार्थिकत्वस्यापि निषेधः कर्तव्यः। तत्र उपयुक्तं पारमार्थिकत्वं किम् इति, तत्र इदमपि समाधानान्तरं दीयते। इत्युक्ते वक्ष्यमाणं समाधानं पूर्वोक्तस्थलेपि योजयितुं शक्यं। पारमार्थिकत्वं नाम कालत्रयाबाध्यत्वम् इत्येव निर्वक्तव्यमिति नास्ति। इदमेकं निर्वचनं। पारमार्थिकत्वस्य अन्यदपि रूपं यदि प्रदर्शयितुं शक्यते तर्हि अनवस्था वारयितुं शक्यते। प्रपञ्चस्य पारमार्थिकत्वाकारेण निषेधः इत्युक्ते कालत्रय अबाध्यत्वेन रूपेण निषेधः। कालत्रयाबाध्यत्वरूपस्य पारमार्थिकत्वस्य अन्येन पारमार्थिकत्वेन निषेधः। किं तत् पारमार्थिकत्वान्तरम् इत्युक्ते तत्र ब्रह्मानन्दस्वामिभिः उक्तं, ब्रह्ममात्रविषयिणी काचन वृत्तिः स्वीकर्तव्या, अखण्डाकारवृत्तिः। ब्रह्मज्ञानम् इत्युच्यते किल, अखण्डाकारवृत्तिः ब्रह्ममात्रविषयिणी वृत्तिः। एका वृत्तिः तद्व्यक्तित्वेन स्वीकर्तव्या। इयं वृत्तिः विषयतासम्बन्धेन कुत्र अस्ति? ब्रह्मण्येव अस्ति। यतः ब्रह्ममात्रविषयिणी वृत्तिः सा। ब्रह्ममात्रविषयिणी इयं वृत्तिः विषयतासम्बन्धेन कुत्र अस्ति? ब्रह्मण्येव अस्ति। भवतः किमपेक्षते? ब्रह्मण्येव विद्यमानः कश्चित् धर्मः पारमार्थिकत्वम् इत्यपेक्षते। तर्हि विषयतासम्बन्धेन ब्रह्मण्येव विद्यमाना इयं धीः पारमार्थिकत्वम् इति स्वीक्रियताम्। रीतिः ज्ञातव्या। ब्रह्मविषयकं ज्ञानमेव पारमार्थिकत्वम् इति। इदं तार्किकैरेव अवगन्तुं शक्यते। तर्कशास्त्रस्य रीतिः ज्ञातव्या, अन्यथा किमपि उच्यते इत्येव स्यात्। किमपि उच्यते इति स्यात्, तथा न। अत्र न कोऽपि क्लेशः। पारमार्थिकत्वं नाम कश्चन धर्मः। कुत्र विद्यमानः धर्मः? ब्रह्मण्येव विद्यमानः धर्मः। तावदेव खलु। मया उच्यते किं नाम पारमार्थिकत्वम् इत्युक्ते धीः। का धीः? ब्रह्ममात्रविषयकधीः। ब्रह्ममात्रविषयकधीः ब्रह्मण्येव वर्तते। केन सम्बन्धेन? विषयतासम्बन्धेन। समाप्तं। तावदेव। एवञ्च पारमार्थिकत्वं नाम ब्रह्ममात्रविषयिणी धीः तद्व्यक्तित्वेन पारमार्थिकत्वम् एवं निवेश्यते। तथा च पारमार्थिकत्वस्य रूपद्वयं जातम् इदानीम्। एतावता अनवस्था परिहृता। कथं परिहृता इत्युक्ते प्रपञ्चस्य कालत्रय अबाध्यत्वरूपेण पारमार्थिकत्वेन निषेधः। कालत्रयाबाध्यत्वरूपस्य पारमार्थिकत्वस्य विषयतासम्बन्धेन या तद्धीः तद्व्यक्तित्वेन स्वीकृत्य तेन रूपेण निषेधः। पुनः तद्धीः निषेधव्या भवति, सापि ब्रह्मातिरिक्तपदार्थः। तस्याः कथं निषेधः? कालत्रयाबाध्यत्वरूपपारमार्थिकत्वेन निषेधः। अत्रैव स्थगितम्, इतः परम् अग्रे न गच्छति। कालत्रयाबाध्यत्वरूपस्य पारमार्थिकत्वस्य तद्धीरूपपारमार्थिकत्वेन निषेधः। तद्धीः एव पारमार्थिकत्वम्। अतएव तद्व्यक्तित्वेन गृह्यमाणा धीः इति सूचयितुं तद्धीः इति शब्दः प्रयुज्यते। विषयतासम्बन्धेन तद्धीः पारमार्थिकत्वम्। तस्याः कालत्रयाबाध्यत्वरूपेण पारमार्थिकत्वेन निषेधः। कालत्रयाबाध्यत्वरूपस्य पारमार्थिकत्वस्य तद्धीरूपपारमार्थिकत्वेन निषेधः। समाप्तम्। अत्रैव इतः परम् अग्रे न गच्छति। तस्यापि अन्येन अन्येन इति नास्ति। अनयोर्द्वयोर्मध्ये एकं स्वीकृत्य अपरस्य ताडनम्, अपरं स्वीकृत्य एतस्य ताडनम् इत्येवम् अनयोर्द्वयोरपि निषेधः सम्भवति इत्येवं रूपेण
अनवस्थापरिहारे कोऽपि क्लेशो नास्ति। एवञ्च भवदुक्तदोषभयात् मया पारमार्थिकत्वाकारेण निषेधः इति पक्षस्त्यज्यते इति तु नास्ति। सोऽपि पक्षः अपेक्षते चेत् स्वीक्रियतां तत्र दोषो नास्ति इति उक्तं ब्रह्मानन्दीये। अन्येपि अनेके विषयाः मध्ये वक्तव्याः भवन्ति। इदानीं पङ्क्त्यर्थं व्याख्याय अग्रे गमिष्यामि। यदा सिद्धिः समाप्यते, सिद्धिर्नाम अस्माकं यः पाठ्यभागः समाप्यते, ततः परं यदि समयो वर्तते तर्हि ब्रह्मानन्दीये विद्यमानान् अन्यान् अपि विशेषान् निरूपयिष्यामः। इतः परम् एतावता स्वरूपेण निषेध एव अस्माकम् अभिमतः इति तु समर्थितम्। नन्वेवम् अत्यन्त असत्वापातः प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वं हि अन्यत्र असत्त्वेन सम्प्रतिपन्नस्य घटादेः सर्वत्र त्रैकालिकनिषेधप्रतियोगित्वं पर्यवसितम्। भवदीय मिथ्यात्वलक्षणम् असति अतिव्याप्तम् इति लक्षणदृष्ट्या उच्यते चेत् भवदीयं मिथ्यात्वलक्षणम् असति अतिव्याप्तमस्ति, अथवा प्रपञ्चस्य असत्त्वमेव भवता साधितं स्यात्। एतादृशं स्वरूपं साध्यत्वेन यदि निवेश्यते तर्हि प्रपञ्चस्य अत्यन्त असत्त्वमेव भवता साधितं स्यात्। कथम् इत्युक्ते त्रैकालिकनिषेधप्रतियोगित्वं प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वम् इत्युक्तम्। प्रतिपन्नोपाधौ इत्युक्ते यत्र प्रतीयते तत्र इत्यर्थः वर्णितः। यः कोऽपि पदार्थः यत्र प्रतीयते, यत्र यत्र प्रतीयते तत्र सर्वत्र तस्य निषेधे कृते कुत्रापि सः पदार्थो नास्ति इत्येव खलु लभ्यते। तदेव भवताम् अपेक्षते च, तदेव भवताम् अपेक्षते च। घटः कपाले प्रतीयते समवायसम्बन्धेन इति मन्यताम्। तत्र समवायसम्बन्धेन तस्य निषेधः क्रियते। संयोगसम्बन्धेन भूतले प्रतीयते, तत्र संयोगसम्बन्धेन निषेधः क्रियते। एवञ्च येन येन सम्बन्धेन यत्र कुत्रचित् सः पदार्थः प्रतीयते अथवा प्रत्येतुम् अर्हति तत्र सर्वत्र तेनैव सम्बन्धेन निषेधः इष्यते। युष्माकं यत्र प्रतीयते तत्रैव खलु सः अन्ततो गत्वा भवति चेत् भवति। कश्चित् पदार्थः यदि भवति तर्हि यत्र प्रतीयते तत्र भवति, अन्यत्र भवति वा? अन्यत्र तु न भवति। एवञ्च अन्यत्र, अन्यत्र नाम प्रतीति विशेष्याद् अन्यत्र तस्य अभावस्तु सिद्ध एव। यत्र प्रतीयते तत्रापि नास्ति इति भवता इदानीम् अनुमानेन साध्यते। एवं स्थिते कुत्रापि नास्ति इति आयाति। तर्हि सर्वत्र त्रैकालिकनिषेधप्रतियोगित्वम् इत्यत्र लक्षणं पर्यवस्यति। सर्वत्र विद्यमानः यः अत्यन्ताभावः तत् प्रतियोगित्वं मिथ्यात्वम् इति उक्तं स्यात्। एवं सति इदमेव खलु असत्वं नाम इति पृच्छति। यत् कुत्रापि नास्ति तदेव असत् इत्युच्यते इति आशयः। तस्मात् पृच्छति, पुनः पश्यामः, पठामः। ननु एवम् अत्यन्त असत्वापातः प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वं हि अन्यत्र असत्त्वेन सम्प्रतिपन्नस्य घटादेः, अन्यत्र अविद्यमानत्वेन सर्वेषां सम्मतस्य घटादेः सर्वत्र त्रैकालिकनिषेधप्रतियोगित्वं पर्यवसितम्। अन्यथा तेषाम् अन्यत्र सत्त्वापातात्, अन्यथा इत्युक्ते यत्र प्रतीयते तत्रैव मया निषिध्यते न अन्यत्र इति भवताम् आशयो वा? तथा न। अन्यत्र तु न, अन्यत्र तन्नास्ति इति न साधनीयम्। अन्यत्र तस्य अभावस्तु सिद्धो वर्तते। यत्र प्रतीयते तत्रैव मया निषिध्यते इत्युक्ते तर्हि अन्यत्र सत्त्वं स्यात्। अन्यत्र सत्त्वमादाय अर्थान्तरता स्यात् खलु। यत्र प्रतीयते तत्र नास्ति इत्येव अभिप्रायेण मिथ्यात्वं यदि साध्यते, अन्यत्र सत्त्वम् अनुमन्यते, अन्यत्र पदार्थस्य सत्त्वम् अनुमन्यते, तर्हि मिथ्यात्वं न सिद्ध्येत्, अन्यत्र सत्त्वं स्यात्।
न हि तेषाम् अन्यत्र सत्ता सम्भवति इति त्वदुक्तेश्च। त्वदुक्तिर्नाम चित्सुखाचार्याणाम् उक्तिः। प्रतिपन्नोपाधौ निषेधे कृते अन्यत्र पुनः नैव निषेद्धव्यम्। यतोहि तेषां न हि अन्यत्र सत्ता सम्भवति, अन्यत्र सत्ता न भवत्येव इति चित्सुखाचार्यैः उक्तमस्ति। तथा च कथम् असद्वैलक्षण्यम् इति। प्रपञ्चस्य असद्वैलक्षण्यमेव न स्यात्। मिथ्यात्ववादिनां मते प्रपञ्चस्य असत्वमेव साधितं स्यात्, न तु मिथ्यात्वम् इति शङ्का। न हि शशशृङ्गादेरितोऽन्यदसत्वम्। शशशृङ्गम् असत् इत्युच्यते। किं तत् शशशृङ्गस्य असत्वं? सर्वत्र त्रैकालिकनिषेधप्रतियोगित्वम् इति कुत्रापि नास्ति इत्यर्थः। सर्वत्र त्रैकालिकनिषेधप्रतियोगित्वमेव शशशृङ्गादेरसत्वम्। तदेव भवदीयं मिथ्यात्वस्वरूपं तदेव पर्यवसितम् इति। इदानीम् एवं पूर्वपक्षः जातः। अस्य परिहाराय वस्तुगत्या किं कर्तव्यम्? असत्वस्य अन्यत् स्वरूपं भवति वा इति पर्यालोचनीयम्। मिथ्यात्वापेक्षया असत्वं यदि प्रकारान्तरेण निर्वक्तुं शक्यते तर्हि अस्माकं दोषः वारयितुं शक्यते। पूर्वपक्षिणा पृष्टः दोषः वारयितुं शक्यते। तदा कश्चित् एवं पृच्छति, न च निरुपाख्यत्वमेव तदसत्वम् इति। असत्वं नाम सर्वत्र त्रैकालिकनिषेधप्रतियोगित्वम् इति न, किन्तु निरुपाख्यत्वम्। निरुपाख्यत्वम् निरुपाख्यत्वं नाम शब्देन अप्रतिपाद्यमानत्वं, शब्देन प्रतिपादयितुम् अशक्यत्वम् इति। शब्दवृत्त्यविषयत्वम् इत्यादि अर्थः निरुपाख्यम् इत्यस्य। उपाख्या नाम वाचकशब्दः। उपाख्या। निरुपाख्यत्वं वाचकशब्दशून्यत्वम् इति। तत्र उच्यते निरुपाख्यपदेनैव ख्यायमानत्वात् इति। निरुपाख्यम् इति पदेन असदुच्यते खलु, असत् निरुपाख्यम् इत्युच्यते। तर्हि निरुपाख्यपदेनैव असत् उपस्थापयितुं शक्यते। एवञ्च तत् प्रतिपादकं पदं नास्ति इति न वक्तुं शक्यते इति। नापि अप्रतीयमानत्वम् असत्वम् इति अग्रे गतम्। वस्तुगत्या अत्र खण्डनं न कृतम् इत्येव। निरुपाख्यत्वम् असत्वम् इति वक्तुं शक्यते, कोऽपि दोषो नास्ति। अनेन उक्तं निरुपाख्यपदेनैव ख्यायमानत्वात् निरुपाख्यत्वम् असत्वम् इति न इति। तथा न, निरुपाख्यत्वमेव असत्वम्। कथम् इत्युक्ते उपाख्या नाम वाचकशब्दः इति मया उक्तम्। उपाख्या नाम वाचकशब्दः, शक्त्या तत्प्रतिपादकशब्दः। तादृशशब्दः उच्यताम् असद्विषये। शक्त्या तत्प्रतिपादकः कश्चन शब्दः उच्यताम्, न वक्तुं शक्यते। निरुपाख्यम् इति पदं न शक्तं, सः नञ् समासः। तत्र पदद्वयमस्ति, शक्तद्वयमस्ति। एकया शक्त्या प्रतिपादयितुं केनापि पदेन न शक्यते। यथा घटशब्दः एकया शक्त्या घटं प्रतिपादयति इति। परन्तु अत्र अन्ये इतोपि परिष्कारः अपेक्षते। तस्मिन् विषये इदानीम् अहं न प्रविशामि, अग्रे तं विषयं निरूपयिष्यामि। शक्त्या अप्रतिपाद्यमानत्वम् असत्वम् इत्युक्ते कुत्रचित् सत्पदार्थेषु अतिव्याप्तिर्भवति। लोके केचन पदार्थाः इतोपि भवन्ति शक्त्या प्रतिपादयितुमशक्याः इति कदाचित् पृच्छेत्। परन्तु तत्रापि वारणं कर्तव्यम्। अन्ततो गत्वा सर्वपदेन प्रतिपादयितुं शक्यं, सर्वपदशक्त्या सर्वं प्रतिपादयितुं शक्यम्। असत् तु न, असतः सर्वपदशक्तिविषयत्वमपि नास्ति। असतः शशशृङ्गादेः सर्वपदशक्तिविषयत्वं नास्ति। यतः कश्चन पदार्थो नास्ति खलु। सः पदार्थः खलु, पदार्थो नाम विद्यमानं खलु केनचित् पदेन प्रतिपादयितुं शक्यते। अतः किं क्रियते, असतः निर्देशे कर्तव्ये। यतः सः पदार्थ एव न इति कृत्वा परस्परविरुद्धं किमपि
पदद्वयं घटयित्वा अस्माभिरुच्यते। इदं मया पूर्वमेव उक्तम्। शशविषाणम् इत्युक्ते तत्र शक्तद्वयमस्ति, एकया शक्त्या प्रतिपादनं न शक्यते केनापि पदेन। अस्तु, अग्रे गच्छामः। निरुपाख्यपदेनैव ख्यायमानत्वादिति खण्डनं कृत्वा अत्र अग्रे गतं, परन्तु अत्र इतोपि परीक्षणीयम् अस्ति इति तावदेव। नापि अप्रतीयमानत्वम् असत्वम्, अप्रतीयमानत्वम् असत्वम् इति उच्यतां। प्रपञ्चश्च प्रतीयते, तस्मात् मिथ्या न असत् न, एवं वक्तुं शक्यते किल इत्युक्ते नापि अप्रतीयमानत्वम् असत्वम्, असतः अप्रतीतौ असद्वैलक्षण्यज्ञानस्य असत्प्रतीतिनिरासस्य च असत्प्रतीतिनिरासस्य असत्पदप्रयोगस्य च अयोगात् इति ज्ञायते। असत् यदि न प्रतीयते तर्हि असद्वैलक्षण्यज्ञानमपि न भवति। घटः असद्विलक्षणः इति ज्ञानम् अपेक्षते, ब्रह्म असद्विलक्षणम् इति ज्ञानम् अपेक्षते। असद्विलक्षणत्वं नाम किम्? असत्प्रतियोगिकभेदवत्वम्। भेदो नाम अभावः, अभावज्ञानं प्रति प्रतियोगिज्ञानं कारणं। तर्हि असज्ञानम् अपेक्षते। असतः कदापि प्रतीतिर्न भवति, तर्हि ब्रह्म असद् न इति निषेधो न कर्तुं शक्यते प्रतियोगिज्ञानाभावात् इत्याशयः। असद्वैलक्षण्यज्ञानस्य अयोगात् एवं असत्प्रतीतिनिरासस्य अयोगात्। असत् चेत् न प्रतीयेत इति असतः प्रतीतिः निरस्यते अस्माभिः। तर्हि प्रतीतेः प्रसक्तिरपेक्षते, प्रसक्तिं विना निषेधस्तु न कर्तव्यः। तर्हि निरासः तदा एव सार्थको भवति यदा प्रतीतिः प्रसक्ता भवति। अतः असतः कथञ्चित् प्रतीतिर्वक्तव्या एव इति। न प्रतीयेत इति निषेधस्य अन्यः अभिप्रायः इति च वक्तव्यम्। असत् चेत् न प्रतीयेत इत्युक्ते किञ्चित् योजनीयम्। असत् चेत् तत् सत्त्वेन न प्रतीयेत, सत्तादात्म्यवत्तया न प्रतीयेत, सत्तादात्म्यं न स्यात् इति कश्चन अर्थो वक्तव्यः। असत् चेत् न प्रतीयेत इत्यस्य। अथवा अन्यः कोऽपि अर्थो वक्तव्यः। प्रतीयमानत्वं सत्त्वस्यैव इति अर्थो वक्तव्यः। सत एव, सत्त्वस्य इति न, सत एव प्रतीयमानत्वं। प्रतीयमानत्वं व्यापकं सत्त्वं, प्रतीयमानत्वं व्यापकं सत्त्वं, यत्र यत्र प्रतीयमानत्वं तत्र सत्त्वमेव इति। असत् चेत् न प्रतीयेत इत्यस्य कः अर्थः? प्रतीयमानत्वं व्यापकं भवति सत्त्वम् इत्यर्थः। एवं कश्चित् अर्थः अन्यः वक्तव्यः इति। एवञ्च असतः यदि काचिदपि प्रतीतिर्नास्ति तर्हि असत् चेत् न प्रतीयेत इति प्रतीतिनिरासो व्यर्थः स्यात्। अनन्तरम् असत्पदप्रयोगस्य च अयोगात्। असत्पदप्रयोगः किमर्थं क्रियते? असतः उपस्थापनाय। तद् उपस्थितिरेव न भवति चेत् किमर्थं पदप्रयोगः इति, पदप्रयोगोऽपि न स्यात् इत्येवम् अनेके दोषाः भवन्ति असतः अप्रतीयमानत्वे। अतः अप्रतीयमानत्वम् असत्त्वम् इति वक्तुं न शक्यते, किन्तु सर्वत्र त्रैकालिकनिषेधप्रतियोगित्वम् असत्त्वम् इत्येव वक्तव्यम् इति। तदुपरि पृच्छति न च अपरोक्षतया प्रतीयमानत्वं तत् इति। असत्त्वं नाम अपरोक्षतया प्रतीयमानत्वं। यथा कथञ्चित् प्रतीतिरस्तु, सिद्धान्तेपि असतः विकल्पवृत्त्यात्मिका प्रतीतिः इष्यते। विकल्पवृत्तिः, असद्विषयिणी वृत्तिः विकल्पवृत्तिः इति उच्यते। योगसूत्रे अङ्गीकृता वृत्तिः। अन्तःकरणस्यैव काचन वृत्तिः इयं भवति विकल्पवृत्तिः इति नाम। तादृशविकल्पवृत्तिविषयतया असतः उपस्थितिः। असत् शब्दप्रयोगेण पश्यन्तु, असदिति शब्दोऽपि नञ्समासः, तत्र अंशद्वयमस्ति। एकया शक्त्या प्रतिपादकं पदं तन्न भवतु, कथञ्चित् प्रतिपादयतु केनापि शब्देन। तत्र शब्दं श्रुत्वा जायमाना या वृत्तिः ज्ञानं तत् विकल्पवृत्तिः इति उच्यते। तत्र धीत्वं नास्ति। प्रमाणजन्यवृत्तौ धीत्वम् इत्युच्यते खलु। धीर् ह्रीर् धीर् भीर् इत्येतत् सर्वं मन एव इत्यत्र
धी शब्देन उच्यमाना काचन वृत्तिरन्या तादृशं धीत्वम् अत्र नास्ति। धीत्वं मास्तु, परन्तु काचन वृत्तिरङ्गीक्रियते एव, अन्यथा असतः उपस्थितिर्न स्यात् इति। एवञ्च असतः कथञ्चित् प्रतीतिरस्ति, परन्तु किं नास्ति, अपरोक्षप्रतीतिर्नास्ति इत्याशयः। तथा च अपरोक्षतया अप्रतीयमानत्वम् असत्वम् इत्यस्तु असतः लक्षणं न। नित्यातीन्द्रियेषु अतिव्याप्तेः, नित्यं यद् अतीन्द्रियं वर्तते गुरुत्वादिकं, तत्र अपरोक्षतया अप्रतीयमानत्वम् अस्ति इति कृत्वा तस्यापि असत्वं स्यात्। एवञ्च अपरोक्षतया अप्रतीयमानाः अनेके पदार्थाः वर्तन्ते लोके, तेषां सर्वेषाम् असत्वं स्यात्। नित्यातीन्द्रियेषु अतिव्याप्तेः इति चेत् मैवं खण्डनं क्रियते। सर्वत्रत्रैकालिकनिषेधप्रतियोगित्वं यद्यपि तुच्छ अनिर्वाच्ययोः साधारणं, तथापि क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वम् अत्यन्तासत्वम् अस्माभिः पूर्वमेव उक्तमस्ति। इदानीं तत्र भवदीयपराक्रमः नापेक्ष्यते। असत्वं नाम किम् इति पूर्वमेव उक्तं, तदेव एकवारं स्मर्यताम् तावदेव। सर्वत्र त्रैकालिकनिषेधप्रतियोगित्वम् इति यदस्ति स्वरूपं, तत् असतः अपि अस्ति, मिथ्यापदार्थस्यापि अस्ति। तर्हि मिथ्यापदार्थस्य को विशेषः इत्युक्ते सत्तादात्म्यं वर्तते। असतस्तु सत्तादात्म्यं नास्ति। असत् इति यद्यद् निर्दिश्यते शशविषाणादिकं, तस्य सत्तादात्म्यं नास्ति इत्यर्थः। एवञ्च इदं मया पूर्वमेव विस्तरेण उक्तमस्ति। क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वम् अत्यन्तासत्वम् इत्यस्य लक्षणस्य पर्यवसानं कुत्र? सत्तादात्म्यशून्यत्वम् असत्वम् इति। एवञ्च सत्तादात्म्यशून्यत्वे सति न सत्तादात्म्यवत्वे सति सर्वत्र त्रैकालिकनिषेधप्रतियोगित्वं मिथ्यात्वम्। इदञ्च असति नास्ति। असति सत्तादात्म्यशून्यत्वस्यैव सत्त्वात् असति नातिव्याप्तिः। एवञ्च एतादृशमिथ्यात्वं यदि साध्यते तर्हि प्रपञ्चस्य असत्त्वमेव आपतेत् इति तु चोद्यं न अवतरति इति आशयः जातः। तथापि क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वम् अत्यन्तासत्वम् इति। उपाधौ विद्यमानसत्त्वेन प्रतीतियोग्यत्वं प्रपञ्चस्य अस्ति। ब्रह्मणस्तु स्वतः सद्रूपत्वेन प्रतीतियोग्यत्वम् अस्ति। यस्य तु पदार्थस्य स्वतो वा किञ्चित् उपाधौ विद्यमानसत्त्वम् असत्त्वम् आदाय वा सत्त्वेन प्रतीतियोग्यत्वं नास्ति, तत् असदित्युच्यते। ज्ञातव्यम्। घटः सत्त्वेन प्रतीयते। कथं प्रतीयते? स्वरूपसत्त्वेन न, किन्तु उपाधौ विद्यमानेन सत्त्वेन। उपाधिर्नाम ब्रह्मैव, अधिष्ठानमित्यर्थे अत्र उपाधिशब्दः। अधिष्ठानम् उपाधिशब्देन उच्यते। अस्माकं रीत्या इदानीं विवरणं कर्तव्यं। तर्हि ब्रह्मणि विद्यमानं सत्त्वमादाय घटादेः सत्त्वप्रतीतिः। ब्रह्मणस्तु स्वरूपसत्त्वेन सत्त्वप्रतीतिः। असतः शशशृङ्गादेः सत्त्वप्रतीतिः कदाचित् स्यात्। कदा? शशशृङ्गं सत् इति भवता उच्यते चेत् कदाचित् ततः काचन विकल्पवृत्तिर्भवति किल, कश्चित् शाब्दबोधो भवति, विकल्पवृत्तिः। शशविषाणं सत् इति शाब्दबोधो भवति इति स्वीकुर्मः। नैयायिकास्तु तत्र शाब्दबोधं नाङ्गीकुर्वन्ति योग्यताभावात्। परन्तु योग्यताभावः शाब्दबोधस्य उत्पत्तिं न प्रतिबध्नाति, किन्तु प्रमात्वनिश्चये एव प्रतिबन्धकः इति तु अन्यैः निरूप्यते। अत्यन्तासत्यपि ह्यर्थे ज्ञानं शब्दः करोति हि इत्युक्तं खण्डनकारैः, खण्डनखण्डखाद्ये। अत्र भर्तृहरिणापि उक्तम् इदम्। अत्यन्तासत्यपि ह्यर्थे ज्ञानं शब्दः करोति इत्युक्ते शब्दः वाक्यं प्रयुज्यते चेत् अत्यन्त असत् पदार्थविषयकोऽपि बोधो भवति, शाब्दबोधस्तु भवति। अग्निना सिञ्चेत् इत्युक्तेपि किमुक्तम् अनेन इति ज्ञायते।
शाब्दबोधो जातः स च असङ्गत इत्यन्यदेतत् असङ्गतः योग्यताभावात् एवञ्च योग्यताभावस्तु शाब्दबोधं न प्रतिबध्नाति कश्चित् बोधो भवत्येव बोधस्य प्रमात्वे एव बाधकं भवति इति उच्यते योग्यताभावः एवं स्थिते शशविषाणम् असत् इत्युक्ते कश्चित् बोधो भवति न शशविषाणं सत् इत्युक्ते सत्त्वप्रकारक प्रतीतिर्भवति सत्त्वप्रकारक शशविषाण विशेष्यक प्रतीतिर्भवत्येव इदानीं सत्त्वेन प्रतीयमानत्वं शशविषाणस्यापि अस्ति परन्तु इदं सत्त्वं प्रतीयमानं सत्त्वम् उपाधिगतं सत्त्वं वा तथा नास्ति शब्दप्रयोगबलात् तथा प्रतीतिर्जाता तावदेव घटस्य यथा सत्त्वेन प्रतीतिः सा किं कृता इत्युक्ते स्वाधिष्ठानगतसत्त्वस्य आरोपेण जायमाना सा प्रतीतिः तादृशी सत्त्वप्रकारकप्रतीतिः शशविषाणस्य भवति वा न भवति भवता कश्चित् शब्दप्रयुक्तश्चेत् तद्बलात् तथा प्रतीतिः स्यान्नाम एवञ्च अस्मदीयेन लक्षणेन असति अतिव्याप्तिः वारयितुं शक्यते उपाधौ विद्यमानेन सत्त्वेन प्रतीत्यनर्हत्वम् असत्त्वं प्रपञ्चस्तु उपाधौ विद्यमानेन सत्त्वेन प्रतीति अर्हं भवति उपाधौ सत्त्वेन इत्युक्ते उपाधिगतेन सत्त्वेन इत्यर्थः क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वम् अत्यन्तासत्त्वं तस्य च पर्यवसानं सत्तादात्म्यशून्यत्वम् इत्यत्र तच्च शुक्तिरूप्ये प्रपञ्चे च बाधात् पूर्वं नास्त्येव इति न तुच्छत्वापत्तिः यावत्पर्यन्तं न बाध्यते तावत्पर्यन्तं शुक्तिरूप्यं वा प्रपञ्चो वा सत्त्वेन प्रतीयते एव सत्त्वेन प्रतीयते इत्युक्ते शब्दप्रयोगबलात् प्रतीयते इति न शब्दप्रयोगे सत्यपि प्रतीयते नो चेदपि तत्र उपाधिगतेन इत्युक्ते अधिष्ठानगतेन सत्त्वेन प्रतीयते अतः अत्यन्तासत्त्वापत्तिर्नास्ति एतदेव सदर्थकेन उपाधिपदेन सूचितम् एका पंक्तिः न पठिता तच्च शुक्तिरूपे प्रपञ्चे च बाधात् पूर्वं नास्त्येव इति न तुच्छत्वापत्तिः शुक्तिरूप्यस्य प्रपञ्चस्य च तुच्छत्वापत्तिर्नास्ति न च बाधात् पूर्वं शुक्तिरूप्यं प्रपञ्चो वा सत्त्वेन न प्रतीयते अपि तु प्रतीयते एव इति बाधात् पूर्वं किं न प्रतीयते वा किन्तु प्रतीयते एव जातम् इदानीं तस्य उपसंहारः क्रियते एतदेव सदर्थकेन उपाधिपदेन सूचितम् इति एतदेव सदर्थकेन उपाधिपदेन सूचितम् कुत्र अस्माकं लक्षणे प्रतिपन्नोपाधौ इत्यत्र उपाधिपदं प्रक्षिप्तम् तत्र प्रतिपन्नोपाधौ इत्युक्ते ब्रह्मणि इत्यर्थः खलु प्रपञ्चे यदा निषेधो यदा क्रियते तर्हि प्रतिपन्नोपाधौ ब्रह्मणि सत्पदार्थे अत्यन्ताभावप्रतियोगित्वं प्रपञ्चस्य अस्ति इति किल समर्थनीयं तर्हि तत्र प्रतिपन्नोपाधिपरं पदम् उपाधिपरं तत्र ब्रह्मपरं ब्रह्मैव तत्र उपाधिशब्देन उच्यते तत्रैव मिथ्यापदार्थस्य सर्वस्यापि निषेधः इष्यते तर्हि उपाधिपदं किमर्थं प्रयुक्तम् उपाधिपदं सद्रूपब्रह्मपरं सद्रूपब्रह्मपरमेव उपाधिपदं तर्हि सदित्येव उच्यतां किमर्थम् उपाधिपदं प्रयुक्तम् इत्युक्ते सत्यम् उपाधित्वेन रूपेण तस्य निवेशः कर्तव्यः इति किमपि लक्षणे प्रयोजनं किमपि नास्ति परन्तु किञ्चित् सूचयितुं तथा प्रयुक्तं तस्य निवेशेन किञ्चित् वारणीयं किमपि नास्ति परन्तु किञ्चित् सूचयितुं शक्यते तदर्थं तत् प्रक्षिप्तं वस्तुगत्या अनुमाने सिद्धसाधन अर्थान्तरवारणाय इत्यपि वक्तुं शक्यते किं सूचनीयम् इत्युक्ते एतदेव सूचनीयम् एतदेव सदर्थकेन उपाधिपदेन सूचितम् एतदेव इत्युक्ते प्रपञ्चः अधिष्ठानगतसत्त्वमादाय सत्त्वेन प्रतीयते इति सूचयितुम् अधिष्ठानसत्त्वमादाय सत्त्वेन प्रतीयते न तु
स्वरूपसत्त्वमादाय इति सूचितं। कथं तत् सूच्यते इति चेत् उपाधिर्नाम कः? उपाधिपदस्य महिमा सः वर्तते। उपाधिः इति शब्दस्य कः अर्थः? यः स्वकीयं धर्मम् अन्यत्र प्रदर्शयति सः उपाधिः। यः स्वकीयं धर्मम् अन्यत्र प्रदर्शयति सः उपाधिः। यथा जपाकुसुमम् उपाधिः इति उच्यते। स्फटिके रक्तवर्णो दृश्यते, जपाकुसुमरूप उपाधिबलात् इत्यस्य कोऽर्थः? जपाकुसुमं किं करोति? स्वगतं रक्तवर्णं स्फटिके विद्यमानतया प्रदर्शयति। एतादृशपदार्थः उपाधिशब्देन उच्यते। तर्हि अत्र ब्रह्मणोऽपि सत्पदार्थस्य ब्रह्मणः उपाधिशब्देन निर्देशः कृतः इत्यस्य प्रयोजनं किम्? सः तत्र स्वगतं सत्त्वं प्रपञ्चे प्रदर्शयति। स्वस्मिन् तादात्म्येन अध्यस्ते वस्तुनि इदमेव सत्त्वं प्रकारतया भासितुमर्हति। तस्मात् प्रपञ्चस्य सत्त्वप्रकारकप्रतीतिः उपपादयितुं शक्यते इत्येतत् सूचनाय सदर्थकम् उपाधिपदं प्रयुक्तम् इति। एतेन शून्यवादिनां मतम् आशङ्कितुं न शक्यते इत्यपि। शून्यवादिभिः सदधिष्ठानभ्रमानङ्गीकारेण क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वरूप असद्वैलक्षण्यस्य शुक्तिरूप्ये प्रपञ्चे च अनङ्गीकारात् इति। शुक्तिरूप्ये प्रपञ्चे च शून्यवादिमते असद्विलक्षणत्वं नास्ति इति इदानीम् अस्माभिः उपपादयितुं शक्यते। अन्यथा किं स्यात्? शून्यवादिनां पक्षे एव भवताप्युच्यते इति भवेत्। कथम् इत्युक्ते शून्यवादिनां बौद्धानां मते सर्वं शून्यं, शून्यस्यापि सत्त्वप्रकारकप्रतीतिः तेन इष्यते। यतः प्रतीतिस्तु तेनापि निरूपणीया खलु। शून्यवादी किं ब्रूयात्? अनाद्यविद्यावशात् अत्यन्तशून्योऽपि पदार्थः, असन्नपि पदार्थः, असन्नप्ययं प्रपञ्चः सत्त्वेन प्रतीयते इति वदति। भोः भवानपि तदेव वदति इति अस्माकम् उपरि आक्षेपः स्यात्। तथा न। इदानीं तत्र वैलक्षण्यम् आगतम्। अस्माभिः यादृशम् असत्त्वं यादृशं च सत्त्वं विवक्षितं तत् शून्यवादिनां रीत्या नास्ति। शून्यवादिनं पृच्छतु भवान्, प्रपञ्चः सत्त्वेन प्रतीयते इति भवतापि उच्यते, कथं सत्त्वेन प्रतीयते प्रपञ्चः इति शून्यवादी प्रष्टव्यः। प्रपञ्चः शून्यः त्वन्मते, परन्तु सत्त्वेन प्रतीयते। कथं सत्त्वेन प्रतीयते? शून्योऽपि प्रपञ्चः कथं सत्त्वेन प्रतीयते इत्युक्ते अविद्याबलात् इत्येव सः एकम् उत्तरं वदति, न तु अन्यत् किमपि उत्तरम्। अविद्या बलं किं करोति इति पृष्टे तस्य निरूपणं नास्ति। एवमेव भवति तावदेव, भवति इत्युच्यते तावदेव। अस्माभिस्तथा न। अस्माभिरपि अविद्याबलात् उच्यते, परन्तु अविद्या किं करोति इत्युक्ते अधिष्ठानगतं सत्त्वं प्रपञ्चे प्रकाशयति। यथा अविद्याबलाद् आरोपे जाते, तादात्म्येन आरोपे जाते अधिष्ठाने विद्यमानमेव सत्त्वं प्रपञ्चे प्रकारतया भासयति अविद्या। अविद्या भासयति इत्युक्ते अविद्याबलाद् अध्यासो भवति इत्येव, तेन तथा भवति इति आशयः। तथा च अस्मदीयप्रक्रियायां किं वैलक्षण्यम् इत्युक्ते वस्तुगत्या स्वरूपसत्यः कश्चित् पदार्थो वर्तते ब्रह्म इति। स्वरूपेणैव सत्यः सः पदार्थो वर्तते, तस्मिन् सर्वं तादात्म्येन अध्यस्तम्। एवञ्च सद्रूपे ब्रह्मणि तादात्म्येन अध्यस्तत्वादिदं सर्वं सत्त्वेन प्रतीयते इत्यभिप्रायेण स्वरूपसत्त्वं नास्ति चेदपि मिथ्याभूतस्यापि सत्त्वेन प्रतीतिर्भवति इति अस्माभिः समर्थ्यते। एवं शून्यवादिना समर्थ्यते वा? न। कुतः? शून्यवादी कमपि पदार्थं सत्यं न मन्यते। कोऽपि पदार्थः तन्मते सत्यो नास्ति। अतः अधिष्ठानगतं सत्यं सत्यत्वमादाय आरोप्यं सत्त्वेन भासते इति तदीया प्रक्रिया नास्ति। यतः सः अधिष्ठानमेव नाङ्गीकरोति। निरधिष्ठानकभ्रमवादी सः। अधिष्ठानं विनैव भ्रमो भवति इति, अधिष्ठानमेव नास्ति भ्रमे इत्येवं तस्य पक्षः। शून्यवादिभिः
सदधिष्ठानभ्रमानङ्गीकारेण इति। सदधिष्ठानकभ्रमः सति आरोपः क्रियते इति तु नाङ्गीक्रियते तेन। सदधिष्ठानकभ्रम अनङ्गीकारेण, यतः मया उक्तरीत्या अधिष्ठानमेव नाङ्गीक्रियते तेन इत्येवं क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वरूप असद्वैलक्षण्यस्य सत्त्वेन सत्त्वेन प्रति तथा न क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वरूप असद्वैलक्षण्यस्य शुक्तिरूप्ये प्रपञ्चे च अनङ्गीकारात् इति। शून्यवादिना इदं न अङ्गीक्रियते। उपाधिगतसत्त्वमादाय प्रतीत्यर्हत्वरूपं प्रतीत्यनर्हत्वरूप असद्वैलक्षण्यं प्रपञ्चे शुक्तिरूप्ये च नाङ्गीक्रियते। पङ्क्तिं सम्यक् योजयतु। प्रपञ्चः उपाधिगतं सत्त्वम् आदाय सत्त्वेन प्रतीयते इत्यस्माकं मतम्। असतिति यः उच्यते सः उपाधिगतं सत्त्वमादाय सत्त्वेन न प्रतीयते इति च अस्माकं मतम्। शून्यवादी किं मन्यते? प्रपञ्चः उपाधिगतं सत्त्वम् आदाय सत्त्वेन प्रतीयते इति न मन्यते। तस्मात् शून्यवादिनां रीत्या अस्माभिः यादृशम् असत्त्वम् उच्यते तद् असत्त्वम् अस्त्येव। अस्माभिः यद् असत्त्वं निरुच्यते क्वचिदप्युपाधौ सत्त्वेन प्रतीयमानत्वायोग्यत्वम् इत्युक्ते सत्तादात्म्यशून्यत्वं। सत्तादात्म्यशून्यत्वरूपं यद् असत्त्वं, सत्तादात्म्यशून्यत्वरूपं यद् असत्त्वम् अस्माभिरुच्यमानम् असत्त्वं तत् प्रपञ्चे अस्ति इति अङ्गीकरोति शून्यवादी। यतः प्रपञ्चे सत्तादात्म्यम् अस्ति इति सः अङ्गीकरोति वा न? सत्पदार्थ एव नास्ति तन्मते। तस्मात् सत्तादात्म्यशून्यत्वरूपं यद् असत्त्वम् अस्माभिरुच्यते तत् असत्त्वं शून्यवादी प्रपञ्चस्य शुक्तिरूप्यस्य च अङ्गीकरोति। तस्मात् असद्वैलक्षण्यं तन्मते प्रपञ्चस्य नास्ति। इत्युक्ते अस्माभिः लक्षितस्य असत्त्वस्य, अस्माभिः यादृशम् असत्त्वं लक्षितं तादृश असत्त्वं प्रपञ्चे सः अङ्गीकरोति। अस्माभिः यादृशम् असत्त्वं लक्षितं तादृशम् असत्त्वमेव सः प्रपञ्चे अङ्गीकरोति। तस्मात् तद्वैलक्षण्यं नास्ति। अतः शून्यवादिनां मतस्य अत्र प्रसक्तिर्नास्ति इति। एतावता सः निरूपणप्रकारः समाप्तः। इतः परं किञ्चित् परिष्कारः कर्तव्यः। ननु एवं सति यावत् सदधिकरणकात्यन्ताभावप्रतियोगित्वं पर्यवसितम् इति। यावत् सदधिकरणकात्यन्ताभावप्रतियोगित्वम् इति अन्ततो गत्वा पर्यवसितम्। यावन्ति सद्रूपाणि अधिकरणानि तत्र कुत्रापि न भवति इति स्थितिः। यावत् सदधिकरणक अत्यन्ताभावप्रतियोगित्वम् इत्यस्य सामान्यार्थः। यावत्त्वं साकल्यं सकलानि सद्रूपाणि अधिकरणानि। सद्रूपम् अधिकरणं शून्यवादिमते नास्ति, तस्मात् तन्मतप्रवेशो नास्ति। यावन्ति सद्रूपाणि अधिकरणानि तत्र यः अत्यन्ताभावः तत् प्रतियोगित्वं मिथ्यात्वम् इति शुक्तिरूपे प्रपञ्चे च आयाति। शुक्तिरूप्यस्य अधिकरणम् इत्युक्ते सद्रूपम् अधिकरणं शुक्तिः इत्येव भवतु इदं पदार्थः। तत्र विद्यमानः यः अत्यन्ताभावः रूप्यात्यन्ताभावः तत् प्रतियोगित्वं रूप्ये। प्रपञ्चस्य च नेहना नास्ति किञ्चन इत्यादि श्रुतिबलात् इह ब्रह्मण एव अधिकरणत्वेन ग्रहणे तत्र विद्यमानो यो अत्यन्ताभावः तत् प्रतियोगित्वरूपं मिथ्यात्वं सिद्ध्यति। सद्रूपम् अधिकरणं ब्रह्म। अत्र इदमपि एकम् अवधेयं। लक्षणे यदा प्रवेशः क्रियते तदा अधिकरणत्वेन रूपेण प्रवेशः कृतः, न तु अधिष्ठानत्वेन रूपेण। यद्यपि तद् अधिष्ठानमेव, परन्तु लक्षणं यदा निरूप्यते केवलं लक्षणमेव निरूपणीयं चेत् अधिष्ठानमित्येव वक्तुं शक्यते। अधिष्ठानत्वेनैव निवेशे दोषो नास्ति। परन्तु यदा मिथ्यात्वानुमाने साध्यं वक्तव्यं तदा अधिष्ठानत्वेन रूपेण प्रवेशयितुं न शक्यते। यतोहि अनुमितेः पूर्वं मिथ्यात्वसिद्धेः पूर्वं ब्रह्म अधिष्ठानत्वेन न निरूपयितुं शक्यते।
प्रपञ्चस्तु ब्रह्मणि अध्यस्तः इति यदा निर्णीयते तदा खलु ब्रह्मणः अधिष्ठानत्वं लभ्यते। प्रपञ्चः ब्रह्मणि अध्यस्तः इति कदा निर्णीयते? मिथ्यात्व अनुमितौ उत्पन्नायां सत्यां। ततः पूर्वं तु नास्ति। श्रुत्या उच्यते, परन्तु तत्र विवादग्रस्तम्। इदानीं श्रुतेस्तात्पर्ये विवदमानं प्रति खलु अनुमानप्रयोगः क्रियते, तस्मात् सः विवदमानः अस्ति। अतः ब्रह्म इदानीं मिथ्यात्वानुमितेः पूर्वम् अधिष्ठानत्वेन न गृहीतम् इति कृत्वा अधिष्ठानत्वेन रूपेण इदानीं प्रवेशनं न कर्तव्यं लक्षणे। अतः अधिकरणम् इति रीत्या अधिकरणम् अधिष्ठानम् इत्यनयोः कः भेदः इति चेत् भ्रमनिवृत्तौ सति यत् अबाध्यं तत् अधिष्ठानं। सामान्यभाषया उक्तं स्वकीयरीत्या उच्यते चेत् किं भवति? आरोपकारणीभूत अविद्या विषयत्वम् अधिष्ठानत्वम् इति स्वप्रक्रियानुसारेण। सामान्यप्रक्रियानुसारेण किं वक्तव्यं? यत् यत्र प्रतीयते तस्मिन् बाध्यमाने सत्यपि अबाध्यमानं यद् अवशिष्यते तद् अधिष्ठानम् इति। अधिकरणं नाम किमस्ति? यत् यत्र प्रतीयते तदधिकरणं, तावदेव। यत्र प्रतीयते तदधिकरणम्। इदं पदार्थे तादात्म्येन रजतं प्रतीयते तर्हि इदं पदार्थः अधिकरणं, तावदेव। अधिकरणम् इति शब्दः तथा अभिप्रायेण प्रयुज्यते। एवञ्च यत्र प्रतीयते तत्र निषेधः क्रियते इत्येव आशयः। अतः अधिकरणत्वेन रूपेण प्रवेशं कृत्वा यावत् सदधिकरणकात्यन्ताभावप्रतियोगित्वं मिथ्यात्वम् इति स्वरूपम् इदानीं स्थितम् इति उच्यते। इदानीं कश्चित् परिष्कारः कर्तव्यः। यावत् सदधिकरणकात्यन्ताभावप्रतियोगित्वम् इति यदा उच्यते तर्हि सिद्धसाधनं भवति। आकाशः, आकाशे सिद्धसाधनं भवति। मिथ्यात्वानुमितिः आकाशे सिद्धा। अनुमितेः पूर्वमेव आकाशे इदं स्वरूपं सिद्धं भवति। कुतः? तार्किकरीत्या आकाशस्य आवृत्तिपदार्थत्वेन कुत्राप्यधिकरणे तस्य विद्यमानत्वं नास्ति। एवञ्च आकाशात्यन्ताभावः सर्वत्र वर्तते इत्यपि सः वदति। आकाशात्यन्ताभावः कथं सर्वत्र वर्तते इत्युक्ते आकाशः कुत्रापि न वर्तते इति। वृत्तिनियामकसम्बन्धेन आकाशः कुत्रापि नास्ति इति उच्यते। वृत्तिनियामकसम्बन्धो नाम कः? वर्तते इति प्रतीतिं प्रति कारणीभूतः प्रयोजकीभूतः सम्बन्धः वृत्तिनियामकसम्बन्धः इति उच्यते। आकाशस्य यद्यपि विभुत्वं निरूपणीयं, विभुत्वं निरूपयितुं सर्वैः मूर्तपदार्थैः सह सम्बन्धो वक्तव्यः, संयोगः वक्तव्यः। परन्तु सोऽपि संयोगः न वृत्तिनियामकसंयोगः। वृत्तिनियामकसम्बन्धेन सम्बध्यमानत्वं तु नापेक्ष्यते। सर्वत्र संयोगः मूर्तपदार्थेषु अस्ति चेत् सर्वमूर्तद्रव्यसंयोगित्वरूपं विभुत्वं निरूपयितुं शक्यते। वृत्तिनियामकसम्बन्धेन विद्यमानत्वं नापेक्ष्यते। सर्वोऽपि संयोगः वृत्तिनियामको न, किन्तु पतनप्रतिबन्धकसंयोग एव वृत्तिनियामकः इत्यादिकं निरूपितं तर्कशास्त्रे। तर्हि किं जातं? तथा च केवलान्वय्य अत्यन्ताभावप्रतियोगिषु आवृत्तिषु गगनादिषु तार्किकाणां सिद्धसाधनम् इति। किमुक्तं? केवलान्वय्य अत्यन्ताभावप्रतियोगिषु। केवलान्वयी यः अत्यन्ताभावः, आकाशात्यन्ताभावः केवलान्वयी इति प्रसिद्धं। केवलान्वयी इत्युक्ते सर्वत्र विद्यते इत्यर्थः। सर्वत्र विद्यमानः अत्यन्ताभाव अप्रतियोगित्वं केवलान्वयित्वं। सर्वत्र विद्यमानः यः अत्यन्ताभावः इत्युक्ते आकाशात्यन्ताभावः। आकाशः कुत्रापि न वर्तते तर्हि आकाशात्यन्ताभावः सर्वत्र वर्तते इति आयाति। इति कृत्वा आकाशात्यन्ताभावः केवलान्वयी। एवञ्च केवलान्वयी यः अत्यन्ताभावः आकाशात्यन्ताभावः गगनात्यन्ताभावः तत् प्रतियोगी गगनम् इति आवृत्तिषु गगनादिषु तार्किकाणां सिद्धसाधनं भवति। यतोहि यावन्ति सद्रूपाणि अधिकरणानि गृह्यन्तां, यत्किमपि गृह्यतां, घटो वा पटो वा भूतलं वा, कुत्रापि गगनं नास्ति इति कृत्वा सद्रूपेषु अधिकरणेषु विद्यमानः अत्यन्ताभावः गगनात्यन्ताभावः तत् प्रतियोगित्वं गगने सिद्धं
अनुमानात् पूर्वमेव सिद्धम् इति कृत्वा सिद्धसाधनं भवति। तर्हि किं कर्तव्यं? यदधिकरणं यत् सत् तन्निष्ठात्यन्ताभावप्रतियोगित्वं तस्य मिथ्यात्वम् इति क्रियताम्। किञ्चित् परिष्कारः। यदधिकरणं यत् सत्, यस्य अधिकरणं यत् सत् तन्निष्ठा अत्यन्ताभावप्रतियोगित्वं मिथ्यात्वम्। इदानीं सिद्धसाधनं न भवति, यतः केवलान्वय्य अत्यन्ताभावप्रतियोगिपदार्थः अवृत्तिपदार्थो भवति। गगनम् अवृत्तिपदार्थः, गगनमादाय सिद्धसाधनं वक्तुं न शक्यते इदानीं, यतोहि यत्पदेन गगनस्य ग्रहणे यदधिकरणम् इत्यनेन किमपि अधिकरणमेव वक्तुं न शक्यते। गगनस्य अधिकरणम् अप्रसिद्धम् अवृत्तिपदार्थत्वात्। एवञ्च यदधिकरणं यत् सत् इत्युक्ते इदानीं यच्छब्देन गगनस्य ग्रहणं न सम्भवति इति कृत्वा यदधिकरणं यत् सत् तन्निष्ठात्यन्ताभावप्रतियोगित्वं तस्य मिथ्यात्वम् इति विवक्षायां गगने इदं न समन्वयति। तस्मात् गगने गगनमादाय सिद्धसाधनं वक्तुं न शक्यते। गगने इदं स्वरूपं सिद्धम् इति तु निरूपयितुं न शक्यते। अतः सिद्धसाधनं वारितम्। तर्हि अन्यः एकः प्रश्नः प्रष्टव्यः। गगने समन्वयो नास्ति लक्षणस्य, गगने समन्वयो नास्ति इति जातं। गगनञ्च पक्षे प्रविष्टं, तर्हि गगनस्य मिथ्यात्वं नापेक्षते वा? गगनस्य मिथ्यात्वम् अपेक्षते। तर्हि गगनञ्च पक्षे प्रविष्टं, तत्र मिथ्यात्वरूपं साध्यं नास्ति इति कृत्वा भागासिद्धिः स्यात्। एवं यदि उच्यते तर्हि वक्तव्यं तथा न। एतदनुमानबलेनैव गगनस्यापि किञ्चित् अधिकरणं तन्निष्ठा अत्यन्ताभावप्रतियोगित्वं च सिद्ध्यति। अनुमानात् पूर्वं गगने गगनस्य अधिकरणम् अप्रसिद्धं। तार्किकरीत्या इदानीं चिन्तनीयम्। अनुमानात् पूर्वं अनुमितेः पूर्वं गगनस्य अधिकरणं किमपि नास्ति इति तार्किकरीत्या एव चिन्तयितुं शक्यते। गगनस्य अधिकरणम् अप्रसिद्धं। तस्मात् यस्य अधिकरणं यत् सत् तन्निष्ठात्यन्ताभावप्रतियोगित्वम् इत्युक्ते गगने मिथ्यात्वानुमितेः पूर्वम् इदम् अप्रसिद्धं। यदा तु मिथ्यात्वानुमितिर्भवति तर्हि मिथ्यात्वानुमितिः कथं भवति इत्युक्ते गगनस्यापि किञ्चित् अधिकरणं सम्पाद्य मिथ्यात्वानुमितिर्भविष्यति। कथं? ब्रह्मैव अधिकरणं, ब्रह्मनिष्ठात्यन्ताभावप्रतियोगित्वं गगनस्यास्तु। यदधिकरणं यत् सत् इत्युक्ते गगनस्यापि ब्रह्मैव अधिकरणम् इति स्वीकृत्य इत्यादाय मिथ्यात्वानुमितिः पर्यवस्यति इति वक्तुं शक्यते। एवञ्च गगनमपि अन्तर्भाव्य मिथ्यात्वानुमितिः सिद्ध्यति। तस्मात् गगनस्य मिथ्यात्वं सिद्ध्यति इति वक्तुं शक्यते। मिथ्यात्वे सिद्धे तदेव उच्यते, मिथ्यात्वे सिद्धे इदं लक्षणं गगनेपि आयाति। गगनस्यापि अधिकरणं किञ्चित् प्रसिद्ध्यति इति कृत्वा इति वा योजनीयम्, अथवा अग्रे एते सर्वे परिष्काराः त्यज्यन्ते च। तस्मात् इदानीम् अवान्तररीत्या यदुच्यते तत् परमार्थः इति मत्वा क्लेशः सोढव्यः इत्यपि नास्ति। अग्रे गच्छामः। गगने इदानीं समन्वयो भवति वा न वा इति सर्वं त्यज्यताम्। यः दोषः पृष्टः स तु वारितः। सिद्धसाधनं पृष्टं, सिद्धसाधनं नास्ति। इदानीम् अग्रे गच्छामः। यदधिकरणं यत् सत्, यदधिकरणं नाम यस्य अधिकरणं, यस्य यत् सद्रूपम् अधिकरणं तन्निष्ठात्यन्ताभावप्रतियोगित्वं तस्य मिथ्यात्वम् इति विवक्षायां गगनं यत्पदेन ग्रहीतुं न शक्यते इति कृत्वा गगने किं नास्ति? सिद्धसाधनतारूपदोषो नास्ति। परन्तु इदानीमपि अधिकरणपदेन आवृत्तिनिराकरणेपि संयोगसम्बन्धेन समवायसम्बन्धेन वा यत् घटाधिकरणं समवायसम्बन्धेन संयोगसम्बन्धेन वा घटस्य तन्निष्ठात्यन्ताभावप्रतियोगितया सर्वेषु वृत्तिमत्सु दुरुद्धरं सिद्धसाधनम् इति। अयं सामान्यविषयः। सर्वत्र एतादृश आपादनं कर्तुं शक्यते। संयोगसम्बन्धेन यदस्ति, यत् प्रतीयते सः समवायसम्बन्धेन नास्ति। समवायसम्बन्धेन यस्य यदधिकरणं तत्र अधिकरणे तत् संयोगसम्बन्धेन नास्ति इति एतत् सर्वं सिद्धम् इति कृत्वा सम्बन्धान्तरेण सिद्धिमादाय सिद्धसाधनं वृत्तिमत्सु सर्वत्र भवत्येव इति।
तर्हि किं कर्तव्यं? येन सम्बन्धेन यत् यस्याधिकरणं तेन सम्बन्धेन तन्निष्ठात्यन्ताभावप्रतियोगित्वम् इति उच्यताम्। सुलभतया तार्किकतनयाः अपि इदं वारयन्ति। येन सम्बन्धेन यत् यस्याधिकरणम् इत्युक्ते यत्सम्बन्धावच्छिन्न आधेयता निरूपित अधिकरण तावत् तन्निष्ठ अत्यन्ताभावप्रतियोगित्वम् इत्येवं परिष्क्रियताम्। इदानीम् अन्यं सम्बन्धमादाय तस्य अत्यन्ताभावसिद्धः इति कृत्वा सिद्धसाधनम् आपादयितुं न शक्यते इति चेत् तथा न। एवम् उच्यते चेदपि अव्याप्यवृत्तिषु संयोगादिषु सिद्धसाधनं भवत्येव इति। अव्याप्यवृत्तिषु संयोगादिषु सिद्धसाधनं येन सम्बन्ध कपिसंयोगः अव्याप्यवृत्तिः येन सम्बन्धेन समवायसम्बन्धेन यत् वृक्षः यस्य अधिकरणं कपिसंयोगस्य अधिकरणं तस्मिन्नेव वृक्षे तेनैव सम्बन्धेन समवायसम्बन्धेन कपिसंयोगस्य अत्यन्ताभावः मूलावच्छेदेन सिद्धो वर्तते इति कृत्वा अव्याप्यवृत्तिषु संयोगादिषु सिद्धसाधनम् इदानीमपि अस्ति एव। तर्हि वारणीयं। किं कुर्मः? अग्रे उच्यते येन रूपेण यदधिकरणतया यत् प्रतिपन्नं तेन रूपेण तन्निष्ठात्यन्ताभावप्रतियोगित्वस्य प्रतिपन्नपदेन सूचितत्वात् इति। वस्तुगत्या अत्र आधेयतामादाय निवेशनादिकं न कर्तव्यम्। आधेयता निरूपिताधिकरणताम् आदाय निवेशनं न कर्तव्यम्। आधेयताम् आदाय निवेशनम् इत्युक्ते कुत्र भवति? वस्तुगतिम् आदाय यत्र निरूपणं क्रियते तत्रैव आधेयतायां निवेशनं। यद् वस्तुगत्या यत्र वर्तते तथा विवक्षायाम्। इदानीं वस्तुगत्या वर्तते न वा इत्यत्र विचारो न। यत् यत्र अस्ति इति प्रतीयते, प्रतीतिमादाय निरूपणं कर्तव्यं मिथ्यात्वस्य। यत् यत्र वस्तुगत्या अस्ति एवं रूपेण विवक्षा नास्ति। यत् यत्र विद्यते विद्यमानतया प्रतीयते तत्र तस्य अत्यन्ताभावः साधनीयः। तर्हि प्रतीतिमादाय यदा निरूपणीयं तर्हि प्रकारतायां निवेशनीयं। प्रकारतावच्छेदकसम्बन्धः रूपं च निवेशनीयम् इति अभिप्रेत्य इदानीं परिष्कारः क्रियते। येन रूपेण यदधिकरणतया यत् प्रतिपन्नं तेन रूपेण तन्निष्ठात्यन्ताभावप्रतियोगित्वस्य प्रतिपन्नपदेन सूचितत्वात् इति। परन्तु एतेन किं दोषस्य वारणं जातं वा? न जातम् इति भाति। पश्यतु, येन रूपेण यदधिकरणतया यत् प्रतिपन्नं कपिसंयोगत्वेन रूपेण यदधिकरणतया वृक्षाधिकरणतया वृक्षे विद्यमानत्वेन यदधिकरणतया इत्युक्ते यादृश अधिकरणे विद्यमानत्वेन रूपेण इत्यर्थः। विद्यमानतया यदधिकरणकत्वेन इत्यर्थः। येन रूपेण कपिसंयोगत्वेन रूपेण यदधिकरणत्वेन यदधिकरणवृत्तित्वेन यादृशाधिकरणवृत्तित्वेन वृक्षरूपाधिकरणवृत्तित्वेन यत् प्रतिपन्नं कपिसंयोगः प्रतिपन्नः प्रतीतः तेन रूपेण कपिसंयोगत्वेन रूपेण तन्निष्ठा अत्यन्ताभावप्रतियोगित्वं तादृशवृक्षनिष्ठा अत्यन्ताभावप्रतियोगित्वम् इत्युक्ते इदानीमपि कपिसंयोगे इदं सिद्धमेव। प्रतियोगित्वस्य प्रतिपन्नपदेन सूचितत्वादित्युक्तं। तर्हि किं परिहृतम्? अनेन दोषपरिहृतो वा इत्युक्ते परिहृतम् इत्युच्यते। कथम्? अग्रे पंक्तिं पश्यन्तु। तच्च रूपं सम्बन्धविशेषः अवच्छेदकविशेषश्च इति। तच्च रूपं रूपम् इत्युक्तं खलु। येन रूपेण इत्युक्ते तद् रूपं सम्बन्धविशेषमात्रं न, किन्तु अवच्छेदकविशेषश्च। एवञ्च तथा यदि उच्यते तर्हि पूर्वोक्तदोषो न भवति। न हि सम्बन्धविशेषमन्तरेण भूतले घटाधिकरणता प्रतीयते अवच्छेदकविशेषमन्तरेण वा वृक्षे कपिसंयोगाधिकरणता इति। तथा च येन सम्बन्धविशेषेण येन च अवच्छेदकविशेषेण यदधिकरणता प्रतीतिर्यत्र भवितुमर्हति तेनैव सम्बन्धविशेषेण तेनैव च अवच्छेदकविशेषेण तदधिकरणकात्यन्ताभावप्रतियोगित्वं तस्य मिथ्यात्वम् इति पर्यवसिते क्व सिद्धसाधनम् इति। पश्यतु, योजनं जातं। तथापि एकवारं वक्तव्यं। येन सम्बन्धविशेषेण
कपिसंयोगे योजयितुं शक्यते वा? न शक्यते। कपिसंयोगे इदानीं सिद्धसाधनता न आपादयितुं शक्यते। कुतः? येन सम्बन्धविशेषेण कपिसंयोगः, संयोगो नाम गुणः इति कृत्वा समवायसम्बन्धेन वृक्षे तिष्ठति। अतः कपिसंयोगस्य यः सम्बन्धः वृक्षेण सह अस्ति, सः सम्बन्धः अत्र सम्बन्धविशेषशब्देन ग्राह्यः। तर्हि समवायसम्बन्धेन इत्यर्थः। येन सम्बन्धविशेषेण समवायसम्बन्धेन येन च अवच्छेदकविशेषेण अग्ररूप अवच्छेदकविशेषेण वृक्षे यदधिकरणता प्रतीतिर् यत्र भवितुमर्हति, वृक्षरूप अधिकरणकत्व प्रतीतिः यत्र भवितुमर्हति कपिसंयोगे भवितुमर्हति। तेनैव सम्बन्धविशेषेण समवायसम्बन्धेन तेनैव च अवच्छेदकविशेषेण अग्ररूप अवच्छेदकविशेषेण तदधिकरणक अत्यन्ताभावः इत्युक्ते वृक्षवृत्ति अत्यन्ताभावः। वृक्षवृत्तिः यः अत्यन्ताभावः इत्युक्ते कपिसंयोग अत्यन्ताभावो भवति, परन्तु मूलावच्छेदेन, न तु तेनैव अवच्छेदकविशेषेण। अग्ररूप अवच्छेदकविशेषेण कपिसंयोग अत्यन्ताभावः वृक्षे अस्ति इति तु न एतावता सिद्धं। भवदीय मिथ्यात्वानुमानेनैव तत् साधनीयम्। यदा मिथ्यात्वानुमानेन कपिसंयोगस्य मिथ्यात्वं सिद्ध्यति तर्हि तत्रैव अत्यन्ताभावः तस्य सिद्ध्यति इति कृत्वा क्लेशो नास्ति। एवञ्च मिथ्यात्वानुमितेः पूर्वम् इदं न सिद्धं, मिथ्यात्वानुमितौ सत्याम् इदं सिद्ध्यति च। अतः पक्षे कपिसंयोगप्रविष्टः इति कृत्वा भागासिद्धिर् नास्ति। कपिसंयोगस्य मिथ्यात्वं साधनीयं, गगनस्य मिथ्यात्वं साधनीयं, सर्वं पक्षे प्रविष्टमस्ति। तत्र मिथ्यात्वं न सिद्ध्यति वा इत्युक्ते सिद्ध्यति। एतत् हेतुबलात् अनुमानेन तत्रापि यदवच्छेदेन यत् तत् प्रतीयते तदवच्छेदेनैव तेनैव रूपेण तेनैव च सम्बन्धविशेषेण तस्य अत्यन्ताभावप्रतियोगित्वरूपं मिथ्यात्वं सिद्ध्यत्येव इत्येवं पर्यवसिते क्व सिद्धसाधनं, सिद्धसाधनतारूपदोषो नास्ति इति रीत्या निवेशनादिकं महता यत्नेन कृतं। वस्तुगत्या एतादृशं निवेशनं किमपि नापेक्षते इति अग्रे वक्ष्यते। किमर्थं नापेक्षते इत्यस्य तात्पर्यं गगनम् आदाय सिद्धसाधनं पृष्टं भवता। कुतः? गगनस्य किमपि अधिकरणं नास्ति, तस्मात् गगनात्यन्ताभावः केवलान्वयी सर्वत्र वर्तते इति खलु इति तार्किकाणाम् अभिप्रायम् आदाय सिद्धसाधनं पृष्टं। परन्तु इदमेव नाङ्गीक्रियते इति। गगनाभावः सर्वत्र वर्तते इत्यत्र किमपि प्रमाणं नास्ति इति वक्ष्यते। अनन्तरं कपिसंयोगः अव्याप्यवृत्तिः। यत्र कपिसंयोगः वर्तते तत्रैव अन्यावच्छेदेन तस्य अत्यन्ताभावोऽपि वर्तते इत्यादाय तत्रापि सिद्धसाधनं पृष्टं। तदपि नाङ्गीक्रियते इति वक्ष्यते। इत्युक्ते यदवच्छेदेन कपिसंयोगः प्रतीयते सः अवच्छेदकपदार्थ एव तस्य अधिकरणं। भवता अधिकरणम् अवच्छेदकमिति पृथक् स्वीकृत्य अधिकरणं तु वृक्षः, अग्रं मूलम् इत्येतद्वयम् अवच्छेदकमात्रम् इति खलु तार्किकाणां परिकल्पनम्। इदम् अप्रामाणिकं। तस्मात् यत्र प्रतीयते अग्रे प्रतीयते वा तर्हि अग्रमेव तस्य अधिकरणम्। वृक्षः अधिकरणम् अग्रम् अवच्छेदकम् इति रीतिरेव मास्तु इति कृत्वा तद् निराक्रियते। तर्हि कपिसंयोगमादाय यः दोषः उद्भावितः सः न प्रष्टव्यः। इतः परम् अन्यदपि पृष्टं। संयोगेन घटवति समवायेन घटो नास्ति इत्यादाय अत्यन्ताभावः सिद्धः, तस्मात् सिद्धसाधनं भवति इत्युक्तम्। इदमपि असङ्गतं। कुतः? संयोगेन घटवति घटो नास्ति इति प्रतीतिर्भवति वा? घटो नास्ति इति प्रतीतिस्तु न भवति। यदि भवति तर्हि समवायेन घटो नास्ति इति वक्तव्यं। समवायेन घटो नास्ति इत्यस्य कोऽर्थः? घटसमवायो नास्ति इत्यर्थः। यतः घटस्तु अस्ति एव खलु तत्र। घटस्य निषेधस्तु न केनापि कर्तुं शक्यते। तर्हि संयोगेन घटवति समवायेन घटो नास्ति इति उच्यमानमपि कुत्र पर्यवस्यति इत्युक्ते घटसमवायो नास्ति इत्यत्रैव पर्यवस्यति, न तु घटो नास्ति इत्यत्र। अतः संयोगेन घटवति
समवायेन घटो नास्ति इति प्रतीत्या घटस्य अत्यन्ताभावः मम सिद्धः इति कृत्वा सिद्धसाधनं भवति इति न प्रष्टव्यमेव। यदि प्रश्न एव नास्ति तर्हि तस्य वारणाय एतदेतत् निवेशनीयम् इत्यपि नास्ति खलु। तस्मात् निवेशनमेव नापेक्ष्यते इति अग्रे समर्थयिष्यते। अहम् इदम् अस्य खण्डनं कथं कर्तव्यम् इति ग्रन्थभागः यः अस्ति तस्य व्याख्यानं श्वः करोमि। केवलं पठामि, पश्यतु। यदि पुनः इत्यारभ्य खण्डनं। यदि पुनः ध्वंसप्रागभावप्रतियोगित्वमिव अत्यन्ताभावप्रतियोगित्वमपि आकाशादौ न स्यात् साधकमानाभावस्य तुल्यत्वात् इह आकाशो नास्ति इति प्रत्यक्षप्रतीत्यभावात् अनुमाने च अनुकूलतर्काभावात् सामान्यतो दृष्टमात्रेण ध्वंसप्रागभावप्रतियोगित्वस्यापि सिद्धिप्रसङ्गात् तद्व्यतिरेकेण कस्यचित् कार्यस्य अनुपपत्तेः अभावाच्च एवं संयोगसम्बन्धेन घटवति भूतले समवायसम्बन्धेन घटाभावसत्त्वे मानाभावात् एतावत्पर्यन्तं किमुक्तम्? आकाशात्यन्ताभावः सर्वत्र वर्तते इति मया नाङ्गीक्रियते इति उक्तम्। इदानीं द्वितीयमुच्यते एवं संयोगसम्बन्धेन घटवति भूतले समवायसम्बन्धेन घटाभावसत्त्वे मानाभावात् लाघवेन घटात्यन्ताभावत्वेनैव घटसामानाधिकरण्यविरोधित्वकल्पनात् सम्बन्धविशेषप्रवेशे च गौरवात् घटसमवायमात्रविषयतया प्रतीतेरुपपत्तेः आधाराधेयभावस्य प्रत्यक्षसिद्धत्वेन घटस्य अवृत्तित्वशङ्का अनुदयात् उक्तयुक्तेश्च न घटादेरत्यन्ताभावसामानाधिकरण्यम् एवं संयोगतदभावयोर्न एकाधिकरण्यम्। कपिसंयोगविषये आगच्छति। संयोगतदभावयोर्न एकाधिकरण्यम् अग्रे वृक्षः कपिसंयोगी मूले न इति प्रतीतेः अग्रमूलयोरेव तदभाववत्तया उपपत्तेः। एतावत्पर्यन्तं खण्डनग्रन्थः। तदा तदा इत्युक्ते यदि पुनः इत्यनेन सम्बन्धः। यदि पुनः एवम् आलोचयितुं भवतां सामर्थ्यमस्ति तर्हि तदा सन्मात्रनिष्ठात्यन्ताभावप्रतियोगित्वमेव मिथ्यात्वं वक्तव्यं, किमपि न निवेशनीयम् इति। यदि पुनः एवं पर्यालोचयितुं शक्यते तर्हि किमपि निवेशनीयं नास्ति, कोऽपि क्लेशो नास्ति। अतः सन्मात्रनिष्ठात्यन्ताभावप्रतियोगित्वमेव मिथ्यात्वं मन्तव्यम् इत्युक्त्वा प्रथमतः परिष्कारः कृतः, अनन्तरं परिष्कारो नापेक्ष्यते इति कृत्वा लक्षणनिरूपणं समाप्यमानमस्ति। अत्र खण्डनप्रकारस्तु अनन्तरं पश्यामः। अद्य तु पाठो जातः। इतः परं श्वः यथापूर्वं रात्रौ 7:00 श्रीगुरुभ्यो नमः। ओम तत्सत्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते